श्री आञ्जनेय भुजङ्गप्रयातस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिसौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतुं रणोद्वद्विभूतिं भजे वायुपुत्रं सवित्रामित्रम् भजे हेमरं बाबनी नित्यवासं भजे बालभानुप्रभाचारुवासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहतक्षं भजे राम नामातिसम्प्राप्तरक्षम् कृताविलनादं क्षितिक्षिप्तपादं घनक्रान्तभङ्गं कटोस्थोरुजङ्गम् वियद्याप्तकेशं भुजास्लेशितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रवीन्नाब्जाण्डं महासिंहनादद्विशीर्ण त्रिलोकं भजे आञ्जनेयं प्रभुं वज्रकायम् रणेभीषणे मे गणादेसनादे सरूपार्णिमारोपणामित्रमुके कगानं घनानं सुराणां च मार्गे नटन्तं भ्रमन्तं हनुमन्तमीडें गणद्रत्नजम्बारिदम्बोलिदारं गणदन्तनिर्धूतकालो ग्रदन्तम् पदाघातपीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महोग्राहपीडं महोत्पातपीडं महारोगपीडं महोत्रीवपीडं हरत्यास्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियाया सुदा सिन्धुमुल्लङ्घ्यनादो प्रदीप्त सुदा सौषधिस्ता प्रगुप्तप्रभावः क्षणत्रोणशैलस्य सारेण सेतुं विना भू स्वयं का समर्दकपीन्द्रं निरान्तं कमाविस्वलङ्का भवानेन सीतातिशोकापकारीं समुद्रां रौद्रं विनद्रं विलोङ्ग्यो रमानादरामा क्षमानादराम अशोके सशोकं विहाय प्रहर्षम् वनां तद्गनां जीवनां दानवाहं विपाट्या प्रहर्षत हनुमत्वमेवं जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतपीम् भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुम्मत्प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं जायते मित्रसेनात्यमेव प्रसीद प्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्वबाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते भरवरीभूतसूर्याय तुभ्यं नमस्ते कृतमर्थ्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय ब्रह्मचर्यायतुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् నమస్తే నమస్త సంగళాక్షాయతు నమస్తే సదా రామభక్త్యం హనుమద్భుజంగా ప్రయా ప్రభా ప్రదోషీ వ జపన్యస్యతోసి ప్రమోక్తో జపన్యసీ సదా సదావదా రామభక్తిం ప్రయాతి ఫలం పాపనాశం శ్రీరామభక్తి ప్రాప్తి ಅಂದರೂ ಕೂಡ ವಿ